Chapter 3, Sloka 6. Karmendriyani संयम्य, कर्मेन्द्रियाणि संयम्य, कर्मेन्द्रियाणि संयम्य, य आस्ते मनसा स्मरन्, य आस्ते मनसा स्मरन्, य आस्ते मनसा स्मरन्। कर्मेन्द्रियाणि संयम्य, य आस्ते मनसा स्मरन्, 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 कर्मेन्द्रियाणि संयम्य, य आस्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा, इन्द्रियार्थान् विमूढात्मा, इन्द्रियार्थान् विमूढात्मा, मिथ्याचारः स उच्यते, मिथ्याचारः स उच्यते, मिथ्याचारः स उच्यते। इन्द्रियार्थान् विमूढात्मा, मिथ्याचारः स उच्यते, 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 इन्द्रियार्थान् विमूढात्मा, मिथ्याचारः स उच्यते। कर्मेन्द्रियाणि संयम्य, य आस्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा, मिथ्याचारः स उच्यते। Please like and share this video, because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.